आञ्जनेय मङ्गलाष्टगस्तोत्रम् कविश्रेष्ठाय शूराय सुग्रीवप्रियमन्त्रिणे जानकीशोकनाशाय आञ्जनेयाय मङ्गलम् मनोवेगाय उग्राय कालनेमिविदारिणे लक्ष्मणप्राणदात्रे च आञ्जनेयाय मङ्गलम् महाबलाय शान्ताय दुर्दण्डे बन्धमोचना मैरावणविनाशाय आञ्जनेयाय मङ्गलम् पर्वतायुधहस्ताय रक्षकुलविनाचिने श्रीरामपादभक्ताय आञ्जनेयाय मङ्गलम् विरक्ताय सुशीलाय रुद्रमूर्तिस्वरूपिणे ऋषिभिसेवितायास्तु आञ्जनेयाय मङ्गलम् दीर्घबालाय कालाय लिङ्गापुरविदारिणे लिङ्गिनी दर्पनाशाय आञ्जनेयाय मङ्गलम् नमस्तेस्तु ब्रह्मचारिन् नमस्ते, नमस्ते वायुनन्दना नमस्ते गानलोलाय आञ्जनेयाय मङ्गलम् प्रभवाय सुरेशाय शुभदाय शुभात्मने वायुपुत्राय धीराय आञ्जनेयाय मङ्गलम् आञ्जनेयाष्टगमिदं यः पठेत् सततं नरा सिद्ध्यन्ति सर्वकार्याणि सर्वशत्रुविनाशनम्